ॐ श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहृदिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयते तरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तिङन्ते णिच् प्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र दशमः पाठः गतपाठः प्रवृत्तः। दशमस्य अस्य पाठस्य आरम्भे तावत् अर्ति ह्रीव्लीरि क्नुयि इत्यादि सूत्रे क्नुयि इति धातोः रूपाणि क्नोपयति इत्यादीनि अस्माभिः आदौ उक्तानि। विगतपाठे एव अस्य धातोः आरम्भः जातः आसीत्। लुट आरभ्य रूपाणि गते पाठे अस्माभिः उक्तानि सन्ति। ततः तत्रैव क्ष्मायि इत्यपि धातुः पठितः, तस्य रूपाणि अपि दृष्टानि। तदनन्तरम् आदन्तानां धातूनां पुगागमः अपि भवति णौ परतः, तस्य स्थापयति इति उदाहरणं दृष्टं। तस्य च लुङि विशेषः पठितः, तिष्ठते रित् इति। उपधायाः इदादेशः स्यात् चङ्परेणौ अतिष्ठिपत् इति तत्र उदाहरणं दृष्टम्। एवमेव घ्रा इति आदन्तस्य धातोः अपि विशेषः दृष्टः, जिघ्रतेर्वा अजिघ्रपत् अजिघ्रपत् इति रूपद्वयं तत्र दृष्टं। ततः तत्र धातोः उपधायाः ऋकारस्य हृदादेशः विकल्पेन भवति चङ्परेणौ इति उर्रुत् इति सूत्रं यत् चुरादिगणे पूर्वं पठितं, तस्य द्वित्राणि उदाहरणानि तत्र व्याख्यात्रा चर्चितानि। तत्र लुङि एव विशेषः दर्शितः, यतोहि लुङ् सम्बद्ध एव सः विशेषः। अतः अचीकृतत् अचिकीर्तत् अविवृतत् अववर्तत् अमीमृजत् अममार्जत् इत्यादीनि रूपाणि दृष्टानि। ततः पारक्षणार्थकः यः धातुः सोऽपि आदन्तः, किं तस्यापि पुगेव स्यात् वा इति चेत् न, तस्य तु अपवादः लुक् वार्तिककारेण उक्तः। पातेरणौ लुग् वक्तव्यः इत्यनेन वार्तिकेन। अतः लुकि सति नाम णिचि लुकि सति पालि इति धातुः भवति, तस्य पालयति पालयतः पालयन्ति इत्यादीनि रूपाणि अस्माभिः पठितानि। तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्। अमीमृजदिति उपधाया ऋत्वपक्षे रूपम्, अममार्जदिति उपधायाः ऋत्वाभावपक्षे द्वित्वे उरदत्वे उत्तरखण्डे मृजेर्वृद्धिः इति वृद्धौरपरत्वे रूपं, लघुपरत्वाभावान्नसन्वत्वं, पातेरणौ लुगिति लुगागमित्यर्थः, पुकोपवाद इति आदन्तलक्षणपुकोपवाद इत्यर्थः। यद्यपि पालरक्षणे इति धातोरेव सिद्धं, तथापि पुको निवृत्तिः फलम् इति तत्र उक्तम्। पुकः निवृत्त्यर्थम् इदं वार्तिकम् आरभ्यते। अन्यथा तत्र पा एतस्मात् तत्र पुकि सति अनिष्टं रूपं स्यात्। पापि इति धातुः स्यात्, पापयति पापयन्ति पापयतः इत्यादीनि अनिष्टानि रूपाणि स्युः इति भावः। इति एतावत् पर्यन्तः भागः अस्माभिः गते पाठे पठितः। व्याख्यायाः एतावांश्च विशेषः गते पाठे प्रवृत्तः। अयम् अस्माकं क्रमे तत्र दशमः पाठः चुरादिप्रकरणस्य अस्य प्रवृत्तः अभूत्। अधुना तावत् अस्मत्क्रमे चुरादिप्रकरणस्यास्य एकादशः पाठः आरब्धो भवति। एकादशस्य अस्य पाठस्य
आरम्भः अस्माभिः तत्र अभिनवं विचारम् आदाय कर्तव्यः वर्तते। तत्र ओवै शोषणे व्याख्याता कथयति वो विधूनने नाम मूलसूत्रं पठनीयमस्ति। तत्र धातुः स्वीकर्तव्यः वर्तते ओवै शोषणे भुवादिगणे अयम् ओदितधातुः अस्माभिः पठितः। तस्मात् नाम तस्य वै इति अवशिष्यते। तस्मात् णिचि सति आदेच उपदेशेषिति इत्यनेन तत्र आत्मं विधीयते वा इ इत्यवस्थायाम् आदन्तत्वमाश्रित्य अर्तिह्रीव्लीरीक्ष्माय्यातां पुङ्नो इत्यनेन सूत्रेण पुगागमः प्राप्तः। परन्तु पुगागमः अत्र नापेक्षितः, तस्य अपवादः अत्र आरभ्यते। तच्च सूत्रम् अत्र पठ्यते वो विधूनने जुगु इति। तत्र सूत्रे त्रीणि पदानि सन्ति। प्रथमं वः, तदिदं षष्ठ्यन्तं भवति, षष्ठीविभक्तेः एकवचनान्तं। विधूनने इति सप्तम्यन्तं भवति, सप्तमीविभक्तेः एकवचनान्तं। जुक् इति प्रथमान्तं, प्रथमाविभक्तेः एकवचनान्तं भवति। समीचीनम्। तत्र व्याख्याता कथयति ओवै शोषणे इति धातोः कृतात्वस्य वः इति षष्ठ्यन्तम् अर्तिह्री इत्यतः णौ इत्यनुवर्तते। तदाह वातेरित्यादि सूत्रार्थः द्रष्टव्यः। वातेर्जुक् स्यात् णौ कम्पे अर्थे, कम्पनार्थे जुगागमः अत्र भवति वातेः। तदेव ओवै शोषणे इत्येतस्य धातोः। कथयति पुकापवादो जुगु, पुकः अपवादः अयं भवति इति। एवं किल। परन्तु कम्पार्थे धातूनाम् अनेकः अर्थः भवति इति सूत्रकारस्य एतादृशवचनैः ज्ञायते। वो विधूनने जुक् नाम विधूननार्थे तत्र वै ओवै इति धातोः जुगागमः भवति इति। तर्हि प्रकृते वाज् इ वाजि इति ण्यन्तः एष धातुः सम्पन्नः भवति। अस्य रूपाणि वदामः। अत्र लटिपरस्मैपदपक्षे तत्र वाजयति, वाजयतः, वाजयन्ति, वाजयसि, वाजयथः, वाजयथ, वाजयामि, वाजयावः, वाजयामः। आत्मनेपदपक्षे वाजयते, वाजयेते, वाजयन्ते, वाजयसे, वाजयेथे, वाजयध्वे, वाजये, वाजयावहे, वाजयामहे। ततः लिटि परस्मैपदपक्षे वाजयाञ्चकार, वाजयाञ्चक्रतुः, वाजयाञ्चक्रुः, वाजयाञ्चकर्थ, वाजयाञ्चक्रतुः, वाजयाञ्चक्र, वाजयाञ्चकार, वाजयाञ्चकर, वाजयाञ्चकृव, वाजयाञ्चकृव। भूरिटि वाजयां बभूव, वाजयां बभूवतुः, वाजयां बभूवुः, वाजयां बभूवथुः, वाजयां बभूव, वाजयां बभूविथ, वाजयां बभूवथुः, वाजयां बभूव, वाजयां बभूव, वाजयां बभूविव, वाजयां बभूविम। असिरिटि वाजयामास, वाजयामासतुः, वाजयामासुः, वाजयामासिथ, वाजयामासथुः, वाजयामास, वाजयामास, वाजयामासिव, वाजयामासिम। आत्मनेपदे वाजयाञ्चक्रे, वाजयाञ्चक्राते, वाजयाञ्चक्रिरे, वाजयाञ्चक्रात् चक्रुषे, वाजयाञ्चक्राथे, वाजयाञ्चक्रुष्वे, वाजयाञ्चक्रे, वाजयाञ्चक्रुवहे, वाजयाञ्चक्रुमहे। लुटि परस्मैपदपक्षे वाजयिता, वाजयितारौ, वाजयितारः, वाजयितासि, वाजयितास्थः, वाजयितास्थ, वाजयितास्मि, वाजयितास्वः, वाजयितास्मः। आत्मनेपदपक्षे वाजयिता, वाजयितारौ, वाजयितारः, वाजयितासे, वाजयितासाथे, वाजयिताद्वे, वाजयिताहे, वाजयितास्वहे, वाजयितास्महे। लृटि परस्मैपदपक्षे वाजयिष्यति, वाजयिष्यतः, वाजयिष्यन्ति, वाजयिष्यसि, वाजयिष्यथः, वाजयिष्यथ, वाजयिष्यामि, वाजयिष्यावः, वाजयिष्यामः। आत्मनेपदपक्षे वाजयिष्यते, वाजयिष्येते, वाजयिष्यन्ते, वाजयिष्यसे, वाजयिष्येथे, वाजयिष्यध्वे,
वाजयिष्ये वाजयिष्यावहे वाजयिष्यामहे लोटि परस्मैपदपक्षे वाजयतु वाजयतात् वाजयतां वाजयन्तु वाजय वाजयतात् वाजयतं वाजयत वाजयानि वाजयाव वाजयाम आत्मनेपदपक्षे वाजयतां वाजयेतां वाजयन्तां वाजयस्व वाजयेतां वाजयध्वं वाजयै वाजयावहै वाजयामहै लङि परस्मैपदपक्षे अवाजयत् अवाजयताम् अवाजयन् अवाजयः अवाजयतम् अवाजयत अवाजयम् अवाजयाव अवाजयाम आत्मनेपदपक्षे अवाजयता अवाजयेताम् अवाजयन्त अवाजयथाः अवाजयेथाम् अवाजयध्वम् अवाजयै नैव अवाजये अवाजयावहि अवाजयामहि विधिलिङ्गे परस्मैपदपक्षे वाजयेत् वाजयेतां वाजयेयुः वाजयेः वाजयेतं वाजयेत वाजयेयं वाजयेव वाजयेम आत्मनेपदपक्षे वाजयेत वाजयेयातां वाजयेरन् वाजयेथाः वाजयेयाथां वाजयेध्वं वाजयेय वाजयेवहि वाजयेमहि ततः आशीलिङ्गे परस्मैपदपक्षे वाज्यात् वाज्यास्तां वाज्यासुः वाज्याः वाज्यास्तं वाज्यास्ता वाज्यासं वाज्यास्व वाज्यास्म आत्मनेपदपक्षे वाजयीषीष्ट वाजयीषीयास्तां वाजयीषीरन् वाजयीषीष्ठाः वाजयीषीयास्थां वाजयीषीध्वम् वाजयीषीय वाजयीषीवहि वाजयीषीमहि लुङि परस्मैपदपक्षे अवीवजत् अवीवजताम् अवीवजन् अवीवजः अवीवजतम् अवीवजत अवीवजम् अवीवजाव अवीवजाम आत्मनेपदपक्षे अवीवजता अवीवजेताम् अवीवजन्त अवीवजथाः अवीवजेताम् अवीवजध्वम् अवीवजे अवीवजावहि अवीवजामहि ततः लृङि परस्मैपदपक्षे अवाजयिष्यत् अवाजयिष्यताम् अवाजयिष्यन् अवाजयिष्यः अवाजयिष्यतम् अवाजयिष्यत अवाजयिष्यम् अवाजयिष्याव अवाजयिष्याम आत्मनेपदपक्षे अवाजयिष्यत अवाजयिष्येताम् अवाजयिष्यन्त अवाजयिष्यथाः अवाजयिष्येथाम् अवाजयिष्यध्वम् अवाजयिष्ये अवाजयिष्यावहि अवाजयिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। अग्रे कथयति किं पश्यन्तु कम्पे किं नाम कम्पार्थे एव अयं जुगागमः भवति। कम्पार्थस्तु यत्र नास्ति यत्र शोषणार्थः एव अस्ति नाम ओ वै शोषणे इत्युक्तं खलु तत्र तु प्रकृते जुगागमः न भवति पुगेव भवति इति केशान् वापयति इत्युक्तं खलु व्याख्याता करोति सुगन्धीकरोति इत्यर्थः एषः सुगन्धार्थं स्वीकृतवान् वा इति शोषयति नाम शोषणं करोति इत्यपि भवितुम् अर्हति। ततः इदं प्रत्युदाहरणं तदेव कथयति अत्र वै धातोः पुगेव वा धातोस्तु नेहग्रहणम् अस्तु अग्रे भिन्नः विचारः उच्यमानः अस्ति। तर्हि पुकः पक्षे अपि रूपाणि अत्र कथयामः। वापयति वापयतः वापयन्ति वापयसि वापयथः वापयथ वापयामि वापयावः वापयामः आत्मनेपदपक्षे वापयते वापयेते वापयन्ते वापयसे वापयेथे वापयध्वे वापये वापयावहे वापयामहे लिटि परस्मैपदपक्षे वापयाञ्चकार वापयाञ्चक्रतुः वापयाञ्चक्रुः वापयाञ्चकर्थ वापयाञ्चक्रतुः वापयाञ्चक्र वापयाञ्चकार वापयाञ्चकर वापयाञ्चकृव वापयाञ्चकृम भुविलिटि वापयां बभूव वापयां बभूवतुः वापयां बभूवुः वापयां बभूविथ वापयां बभूवथुः वापयां बभूव वापयां बभूव वापयां बभूविव वापयां बभूविम असिलिटि वापयामास वापयामासतुः वापयामासुः वापयामासिथ वापयामासतुः वापयामास वापयामास वापयामासिव वापयामासिम आत्मनेपदपक्षे वापयाञ्चक्रे वापयाञ्चक्राते वापयाञ्चक्रिरे वापयाञ्चकृषे वापयाञ्चक्राथे वापयाञ्चकृड्वे वापयाञ्चक्रे वापयाञ्चकृवहे वापयाञ्चकृमहे लुटि परस्मैपदपक्षे वापयिता वापयितारो वापयितारः वापयितासि वापयितास्थः वापयितास्था वापयितास्मि वापयितास्वः वापयितास्मः आत्मनेपदपक्षे वापयिता वापयितारो वापयितारः वापयितासे वापयितासाथे वापयिताद्भे वापयिताहे वापयितास्वहे वापयितास्महे लृटि परस्मैपदपक्षे
वापयिष्यति वापयिष्यतः वापयिष्यन्ति वापयिष्यसि वापयिष्यथः वापयिष्यथः वापयिष्यामि वापयिष्यावः वापयिष्यामः आत्मनेपदपक्षे वापयिष्यते वापयिष्येते वापयिष्यन्ते वापयिष्यसे वापयिष्येथे वापयिष्यध्वे वापयिष्ये वापयिष्यावहे वापयिष्यामहे लोटि परस्मैपदपक्षे वापयतु वापयतात् वापयतां वापयन्तु वापय वापयतात् वापयतं वापयत वापयानि वापयाव वापयाम आत्मनेपदपक्षे वापयतां वापयेतां वापयन्तां वापयस्व वापयेथां वापयध्वं वापयै वापयावहै वापयामहै ततः लङि परस्मैपदपक्षे अवापयत् अवापयताम् अवापयन् अवापयः अवापयतम् अवापयता अवापयम् अवापयाव अवापयाम आत्मनेपदपक्षे अवापयता अवापयेताम् अवापयन्ता अवापयथाः अवापयेथाम् अवापयध्वम् अवापये अवापयावहि अवापयामहि इति परस्मैपदपक्षे वापयेत् वापयेतां वापयेयुः वापयेः वापयेतं वापयेत वापयेयं वापयेव वापयेम आत्मनेपदपक्षे वापयेत वापयेयातां वापयेरन् वापयेथाः वापयेयाथां वापयेध्वं वापयेय वापयेवहि वापयेमहि ततः आशीलिङ्गि परस्मैपदपक्षे वाप्यात् वाप्यास्तां वाप्यासुः वाप्याः वाप्यास्तं वाप्यास्ता वाप्यासं वाप्यास्व वाप्यास्म आत्मनेपदपक्षे वापयीषीष्ट वापयीषीयास्तां वापयीषीरन् वापयीषीष्ठाः वापयीषीयास्थां वापयीषीध्वं वापयीषीय वापयीषीवहि वापयीषीमहि ततः लुङि परस्मैपदपक्षे अवीवपत् अवीवपदाम् अवीवपन् अवीवपः अवीवपतम् अवीवपता अवीवपम् अवीवपाव अवीवपाम आत्मनेपदपक्षे अवीवपता अवीवपेताम् अवीवपन्ता अवीवपथाः अवीवपेथाम् अवीवपध्वम् अवीवपे अवीवपावहि अवीवपामहि ततः लृङि परस्मैपदपक्षे अवापयिष्यत् अवापयिष्यताम् अवापयिष्यन् अवापयिष्यः अवापयिष्यतम् अवापयिष्यता अवापयिष्यम् अवापयिष्याव अवापयिष्याम आत्मनेपदपक्षे अवापयिष्यता अवापयिष्येताम् अवापयिष्यन्ता अवापयिष्यथाः अवापयिष्येथाम् अवापयिष्यध्वम् अवापयिष्ये अवापयिष्यावहि अवापयिष्यामहि इति इमानि रूपाणि अत्र पुकः पक्षे भवन्ति पुकि च सति तत्र अर्थभेदोऽपि भवति इत्यपि अस्माभिः ज्ञातम् इदानीम् अग्रे कः विचारः उच्यमानः अस्ति तद्विषये वयं पश्यामः व्याख्याता कथयति वा धातोस्त्विह न ग्रहणं नाम वा गतिगन्धनयोः इति आदादिकः अस्ति खलु कुतः लुग्विकरणत्वात् लुग्विकरणयोः अलुग्विकरणस्यैव ग्रहणम् इति परिभाषा अस्ति खलु कथयति केचित्तु वातेरेव अत्र ग्रहणं न तु वेयः नापि वै इत्यस्य लाक्षणिकत्वात् सानुबन्धकत्वाच्च इत्याहुः दक्षिणप्रतिपदोक्तयोः प्रतिपदोक्तस्यैव ग्रहणं सानुबन्धकत्वाच्च इति कथयति अनुबन्धः कः योजितः इति नाम सूत्रे तु वः इत्येव पठितं खलु अतः कश्चन अनुबन्धः अत्र अस्ति वा इत्यपि जिज्ञासा जायते परन्तु एतद् अन्येषां केषाञ्चन मतं वर्तते अस्तु लक्षणप्रतिपदोक्तपरिभाषायाः उपस्थीतिं कृत्वा तु कथञ्चित् प्रतिपादयेयुः परन्तु सानुबन्धकत्वाच्च इति कदाचित् ग्रन्थान्तरे अस्मिन् विषये व्याख्यातं स्यात् द्रष्टव्यम् अस्तु इदानीम् अग्रे कथयति व्याख्याता आत्वविधायकं सूत्रं स्मारयति इति भवन्तः स्मरेयुः तत्र अस्माभिः लीङ् श्लेषणे इति धातोः पठनसमये तत्र आत्वव्यवस्था काचित् पठिता आसीत् विभाषा लीयतेः इति धातुः तत्र पठितः दैवादिकः सः धातुः आसीत् दिवादिगणे अस्माभिः पठितः आसीत्
तत्र लीङ् इति दिवादौ अस्ति, ली इति क्रयादौ अस्ति, चुरादौ अपि अस्ति, ली द्रवीकरणे श्लेषणार्थकः क्रयादौ अस्ति, श्लेषणार्थकः दिवादावपि अपि अस्ति एव। अस्तु, तर्हि तत्र आम् किं कथयति, विभाषा लीयतेरिति मूले सूत्रं स्मारितं वर्तते किल। तत्र तस्य सूत्रस्य अर्थस्य स्मारणं व्याख्याता कारयन्नस्ति, कुर्वन्नस्ति। पश्यन्तु किं कथयति, लीलीङोः आत्वं वा स्यात् एज् विषये ल्यपि च इति व्याख्यातं प्राक्ष्यन्विकरणे, नाम दिवादौ व्याख्यातं वर्तते इदं सूत्रं। कथयति, तत्र लीयतेः इति यकानिर्देशः, क्व विभाषा लीयतेः, अयं सर्वोपि सिद्धान्तः पूर्वं पठितः अस्ति सम्यक्तया। न तु श्यन्, तेन लीश्लेषणे इति स्नाविकरणस्य लीङ् श्लेषणे इति श्यन्विकरणस्य च ग्रहणम् इति च प्रागुक्तं न विस्मर्तव्यम्। एवं खलु, एवं रीत्या पूर्वम् अस्माभिः व्याख्यानं कृतमस्ति, अतः तन्न विस्मर्तव्यम् इति। अपि च तत्र विशिष्टं व्याख्यानं नाम किं कृतम्, एज् विषये ल्यपि च इति निमित्तद्वयमस्ति तत्र। अपि च लीङ् विकल्पेन आत्वं भवति, नाम एकस्मिन् पक्षे आत्वं भवति, अपरस्मिन् पक्षे आत्वं न भवति इति भावः। समीचीनम्। इदानीम् अत्र कश्चन विशेषः अग्रे उच्यमानः वर्तते। तत्र अग्रे सूत्रं पठ्यते, तत्र णिचि काचित् विशिष्टा व्यवस्था उच्यमाना वर्तते। नाम णौ परतः अत्र कश्चन विशिष्टः आगमः उच्यमानः वर्तते, सः द्रष्टव्यः वर्तते। अस्तु, सूत्रं वर्तते, लीलोर्नुग्लुकावन्यतरस्यां स्नेहनिपातने इत्यस्ति। तत्र सूत्रस्य पदच्छेदः आदौ अस्माभिः द्रष्टव्यः। तत्र लीलोः इति षष्ठ्यन्तं पदं भवति, नुग्लुकौ इति प्रथमान्तं भवति, अन्यतरस्याम् इति सप्तमी विभक्तिप्रतिरूपकम् अव्ययं भवति, स्नेहनिपातने इति सप्तम्यन्तं पदं भवति। ततः विग्रहः ज्ञेयः, लीश्च लाश्च लीलौ तयोः लीलोः, एवम् अत्र विग्रहः क्रियते। तद्व्याख्यातः कथयति, लीला इत्यनयोः षष्ठी द्विवचनम् इति। ततः नुग्लुकौ, नुक् च लुक् च, नुग्लुकौ इतरेतरयोगद्वन्द्वः भवति। स्नेहस्य निपातनं स्नेहनिपातनम्। अत्र निपातनं नाम अस्माकं तत्र व्याकरणशास्त्रे सूत्रेषु निपातनं यत् क्रियते तन्न, अत्र निपातनस्य विशिष्टः अर्थः वक्ष्यते, सूत्रार्थकारेण व्याख्यात्रापि वक्ष्यते। ततः व्याख्याता कथयति, णाविति, नाम सूत्रार्थः द्रष्टव्यः, लीयतेः लातेश्च, ला नाम तद् ला आदाने इत्यादयः धातवः सन्ति खलु, तेऽपि अत्र वर्तन्ते इति भावः। लातेश्च क्रमान्नुग्लुकावागमौ वा स्तः णौ स्नेहद्रवे इति। व्याख्याता कथयति, अर्तिह्री इत्यतस्तदनुवृत्तेरिति भावः, णौ इति ततः अनुवर्तते। स्नेहस्य तैलस्य, नाम स्नेहः नाम तैलस्यापि नामान्तरं भवति, यतोहि तत्र स्नेहः भवति। निपातनं, निपातनं नाम द्रावणं, नाम तस्य द्रवीकरणम् इति भावः। स्नेहनिपातनं
तदाह स्नेहद्रवे इति मूले उक्तं खलु स्नेहद्रवे, तर्हि स्नेहनिपातनशब्दात् अत्र अयम् अर्थः ग्राह्यः। वयं पात्रे वा अथवा कटाहे वा तस्य तद् पात्रं वा कटाहम् उष्णीकृत्य तत्र स्नेहं तैलं स्थापयामः। कुतः? तस्य द्रावणं भवतु, नाम तस्मिन् यदि कश्चन स्थूलत्वं वर्तते यदि, तर्हि तत् स्थूलत्वम् अपगतं भवतु, तद् द्रवीभूतं भवतु, येन तत्र खाद्यानां निर्माणं सौकर्येण सम्भवेत्, अथवा तस्मिन् पक्वानि भर्जितानि वा तस्मिन् भर्जितानि खाद्यानि सम्यक्तया सिद्धानि भवेयुः, एतदर्थम्। अस्तु, स्नेहद्रवे इति। अस्तु, अग्रे गच्छति। आम्, आत्वाभावपक्षे आह विलीनयति इति। एवं खलु, नाम तत्र नुगागमपक्षे अपि च लीयतेः लातेश्च क्रमान् नुग्लुकागमौ वा स्तः इति खलु उच्यते। अतः प्रकृते किमुच् उक्तम्? आत्वा भावपक्षे आह विलीन, नाम यस्मिन् पक्षे आत्मन् न भवति, मानव तदेव विउपसर्गपूर्वकात् ली धातुः भवति। बहुत्र गणेषु अयं धातुः पठितः अस्ति, सः अस्माभिः दृष्टः एव, स्मृतः एव। अतः विली णिच् प्रेरणार्थकः लिच् भवति, णिच् भवति, ततः च धातोः नुगागमः भवति। अपि च अयं एतौ नुग्लुकावपि विकल्पेन भवतः। अतः विलीन इति व्याख्याता कथयति लीलिङ्गोः ईकारान्तयोः नुकिरूपं द्रवीकरोति इत्यर्थः। एवं खलु। अतः तत्र आत्वाभावपक्षे नुकि सति तत्र रूपं विलीनयति इति भवति। अतः अस्य रूपाणि वदामः। लटि परस्मैपदपक्षे विलीनयति, विलीनयतः, विलीनयन्ति, विलीनयसि, विलीनयथः, विलीनयथ, विलीनयामि, विलीनयावः, विलीनयामः। आत्मनेपदपक्षे विलीनयते, विलीनयेते, विलीनयन्ते, विलीनयसे, विलीनयेथे, विलीनयध्वे, विलीनये, विलीनयावहे, विलीनयामहे। लिटि परस्मैपदपक्षे विलीनयाञ्चकार, विलीनयाञ्चक्रतुः, विलीनयाञ्चक्रुः, विलीनयाञ्चकर्थ, विलीनयाञ्चक्रतुः, विलीनयाञ्चक्र, विलीनयाञ्चकार, विलीनयाञ्चकर, विलीनयाञ्चकृभ, विलीनयाञ्चकृम। भुविलिटि विलीनयां बभूव, विलीनयां बभूवतुः, विलीनयां बभूवुः, विलीनयां बभूविध, विलीनयां बभूवथुः, विलीनयां बभूव, विलीनयां बभूव, विलीनयां बभूविव, विलीनयां बभूविम। असिलिटि विलीनयामास, विलीनयामासतुः, विलीनयामासुः, विलीनयामासिथ, विलीनयामासतुः, विलीनयामास, विलीनयामास, विलीनयामासिव, विलीनयामासिम। आत्मनेपदपक्षे विलीनयाञ्चक्रे, विलीनयाञ्चक्राते, विलीनयाञ्चक्रिरे, विलीनयाञ्चकृषे, विलीनयाञ्चक्राथे, विलीनयाञ्चकृड्भे, विलीनयाञ्चक्रे, विलीनयाञ्चकृभे, विलीनयाञ्चकृमहे। ततः लुटि परस्मैपदपक्षे विलीनयिता, विलीनयितारौ, विलीनयितारः, विलीनयितासि, विलीनयितास्थः, विलीनयितास्थ, विलीनयितासि, विलीनयितास्थः, क्षन्तव्य विलीनयि उत्तमपुरुषे खलु। विलीनयितास्मि, विलीनयितास्वः, विलीनयितास्मः। आत्मनेपदपक्षे विलीनयिता, विलीनयितारौ, विलीनयितारः, विलीनयितासे, विलीनयितासाथे, विलीनयिताध्वे, विलीनयिताहे, विलीनयितास्वहे, विलीनयितास्महे। ततः लृटि परस्मैपदपक्षे विलीनयिष्यति, विलीनयिष्यतः, विलीनयिष्यन्ति, विलीनयिष्यसि, विलीनयिष्यथः, विलीनयिष्यथ, विलीनयिष्यामि, विलीनयिष्यावः, विलीनयिष्यामः। आत्मनेपदपक्षे विलीनयिष्यते, विलीनयिष्येते, विलीनयिष्यन्ते,
विलीनयिष्यसे, विलीनयिष्येथे, विलीनयिष्यध्वे, विलीनयिष्ये, विलीनयिष्यावहे, विलीनयिष्यामहे। ततः लोटि परस्मैपदपक्षे विलीनयतु, विलीनयतात्, विलीनयतां, विलीनयन्तु, विलीनय, विलीनयतात्, विलीनयतं, विलीनयत, विलीनयानि, विलीनयाव, विलीनयाम। आत्मनेपदपक्षे विलीनयतां, विलीनयेतां, विलीनयन्तां, विलीनयस्व, विलीनयेथां, विलीनयध्वं, विलीनयै, विलीनयावहै, विलीनयामहि। लङि परस्मैपदपक्षे व्यनीलयत्, व्यलीनयत्, व्यलीनयतां, व्यलीनयन्, व्यलीनयथाः, व्यलीनयेथां, व्यलीनयध्वं, व्यलीनये, व्यलीनयावहि, नैव क्षन्तव्य, पुनः वदामि मध्यमपुरुषे विलीनय, विलीनया, विलीनयः, विलीनयतं, पुनः असङ्गतिः जाता। आरम्भात् पुनः वदामि परस्मैपदपक्षे व्यलीनयत्, व्यलीनयतां, व्यलीनयन्, व्यलीनयः, व्यलीनयतं, व्यलीनयत, व्यलीनयं, व्यलीनयाव, व्यलीनयाम। इति परस्मैपदपक्षे। आत्मनेपदपक्षे व्यलीनयत, व्यलीनयेतां, व्यलीनयन्त, व्यलीनयथाः, व्यलीनयेथां, व्यलीनयध्वं, व्यलीनये, व्यलीनयावहि, व्यलीनयामहि। ततः विलीनि परस्मैपदपक्षे विलीनयेत्, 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 विलीनयेतां, विलीनयेयुः, विलीनयेः, विलीनयेतं, विलीनयेत, विलीनयेयं, विलीनयेव, विलीनयेम। आत्मनेपदपक्षे विलीनयेत, विलीनयेयातां, विलीनयेरन्, विलीनयेथाः, विलीनयेयाथां, विलीनयेध्वं, विलीनयेय, विलीनयेवहि, विलीनयेमहि। ततः आशीलिङ्गि परस्मैपदपक्षे विलीन्यात्, विलीन्यास्तां, विलीन्यासुः, विलीन्याः, विलीन्यास्तं, विलीन्यास्ता, विलीन्यासं, विलीन्यास्व, विलीन्यास्म। आत्मनेपदपक्षे विलीनयिषीष्ट, विलीनयिषीयास्तां, विलीनयिषीरन्, विलीनयिषीष्ठाः, विलीनयिषीयास्थां, विलीनयिषीढ्वं, विलीनयिषीय, विलीनयिषीवहि, विलीनयिषीमहि। ततः लुङि परस्मैपदपक्षे व्यलीलनत्, व्यलीलनतां, व्यलीलनन्त, व्यलीलनः, व्यलीलनतं, व्यलीलनत, व्यलीलनं, व्यलीलनं, व्यलीलनाव, व्यलीलनाम। आत्मनेपदपक्षे व्यलीलनत, व्यलीलनेतां, व्यलीलनन्त, व्यलीलनथाः, व्यलीलनेथां, व्यलीलनध्वं, व्यलीलने, व्यलीलनावहि, व्यलीलनामहि। लृङि परस्मैपदपक्षे व्यलीनयिष्यत्, व्यलीनयिष्यतां, व्यलीनयिष्यन्, व्यलीनयिष्यः, व्यलीनयिष्यतं, व्यलीनयिष्यत, व्यलीनयिष्यं, व्यलीनयिष्याव, व्यलीनयिष्याम। आत्मनेपदपक्षे व्यलीनयिष्यत, व्यलीनयिष्येतां, व्यलीनयिष्यन्त, व्यलीनयिष्यथाः, व्यलीनयिष्येथां, व्यलीनयिष्यध्वं, व्यलीनयिष्ये, व्यलीनयिष्यावहि, व्यलीनयिष्यामहि। अग्रे विलालयति इति रूपं दत्तम् अस्ति। कथयति लीङ्, लीङोः आत्वनुगभावपक्षे आहा विलालयति इति, नाम यस्मिन् पक्षे आत्वन्न भवति, यस्मिंश्च पक्षे नुगागमः न भवति, तस्मिन् पक्षे इदं रूपं भवति विलाययति इति। सम्यक्। अत्र तदेव, नाम प्रकृते लीङ् किमुक्तं, लीङ् लीङोः आत्वनुगभावपक्षे, नाम यस्मिन् पक्षे आत्वन्न भवति अपि च नुगपि न भवति, नुग्लुकौ अन्यतरस्याम् इत्युक्तं खलु। अतः विलाययति इत्युक्तं खलु, एवं विलाययति। अतः प्रकृते किमपि नास्ति, नाम तदेव ली ततश्च णिच् धातोः वृद्धिः आयादेशः लायि, विलायि
इति रूपं सिद्धं भवति। एवं खलु। तत्र अस्य रूपाणि यदि वदामः तर्हि विलाययति इति एकं रूपं दत्तमस्ति, अन्यानि रूपाणि अत्र वक्तुं शक्यन्ते। तत्र लटि परस्मैपदपक्षे विलाययति, विलाययतः, विलाययन्ति, विलाययसि, विलाययथः, विलाययथ, विलाययामि, विलाययावः, विलाययामः। आत्मनेपदपक्षे विलाययते, विलाययेते, विलाययन्ते, विलाययसे, विलाययेथे, विलाययध्वे, विलायये, विलाययावहे, विलाययामहे। लिटि परस्मैपदपक्षे विलाययाञ्चकार, विलाययाञ्चक्रतुः, विलाययाञ्चक्रुः, विलाययाञ्चकर्थ, विलाययाञ्चक्रतुः, विलाययाञ्चक्र, विलाययान् चकार, विलाययाञ्चकर, विलाययाञ्चक्रुव, विलाययाञ्चक्रुम। भुविलिटि विलाययां बभूव, विलाययां बभूवतुः, विलाययां बभूवुः, विलाययां बभूविथ, विलाययां बभूवथुः, विलाययां बभूव, विलाययां बभूव, विलाययां बभूविव, विलाययां बभूविम। असिलिटि विलाययामास, विलाययामासतुः, विलाययामासुः, विलाययामासिथ, विलाययामासथुः, विलाययामास, विलाययामास, विलाययामासिव, विलाययामासिम। ततः लुटि आत्मनेपदपक्षे लिटि विलाययाञ्चक्रे, विलाययाञ्चक्राते, विलाययाञ्चक्रिरे, विलाययाञ्चक्रिषे, विलाययाञ्चक्राथे, विलाययाञ्चक्रिड्वे, विलाययाञ्चक्रे, विलाययाञ्चक्रिवहे, विलाययाञ्चक्रिमहे। ततः लृटि परस्मैपदपक्षे विलाययिष्यति, विलाययिष्यतः, विलाययिष्यन्ति, विलाययिष्यसि, विलाययिष्यथः, नैव लुट् अस्ति खलु अग्रे। लुटि परस्मैपदपक्षे विलाययिता, विलाययितारौ, विलाययितारः, विलाययितासि, विलाययितास्थः, विलाययितास्थ, विलाययितास्मि, विलाययितास्वः, विलाययितास्मः। आत्मनेपदपक्षे विलाययिता, विलाययितारौ, विलाययितारः, विलाययितासे, विलाययितासाथे, विलाययिताद्वे, विलाययिताहे, विलाययितास्वहे, विलाययितास्महे। ततः लृटि परस्मैपदपक्षे विलाययिष्यति, विलाययिष्यतः, विलाययिष्यन्ति, विलाययिष्यसि, विलाययिष्यथः, विलाययिष्यथ, विलाययिष्यामि, विलाययिष्यावः, विलाययिष्यामः। आत्मनेपदपक्षे विलाययिष्यते, विलाययिष्येते, विलाययिष्यन्ते, विलाययिष्यसे, विलाययिष्येथे, विलाययिष्यध्वे, विलाययिष्ये, विलाययिष्यावहे, विलाययिष्यामहे। ततः लोटि परस्मैपदपक्षे विलाययतु, विलाययतात्, विलाययतां, विलाययन्तु, विलाययता, नैव विलायया, विलाययतात्, विलाययतं, विलाययत, विलाययानि, विलाययाव, विलाययाम। आत्मनेपदपक्षे विलाययतां, विलाययतां, विलाययेतां, विलाययन्तां, विलाययस्व, विलाययेथां, विलाययध्वं, विलाययै, विलाययावहै, विलाययामहि। लङि परस्मैपदपक्षे व्यलाययत्, व्यलाययतां, व्यलाययन्, व्यलाययः, व्यलाययतं, व्यलाययत, व्यलाययं, व्यलाययाव, व्यलाययाम। आत्मनेपदपक्षे व्यलाययत, व्यलाययेतां, व्यलाययन्त, व्यलाययथाः, व्यलाययेथां, व्यलाययध्वं, व्यलायये, व्यलाययावहि, व्यलाययामहि। ततः विधिलिङि परस्मैपदपक्षे विलाययेत्, विलाययेतां, विलाययेयुः, विलाययेः, विलाययेतं, विलाययेत, विलाययेयं, विलाययेव, विलाययेम। आत्मनेपदपक्षे विलाययेत, विलाययेयाथां, विलाययेरन्, विलाययेथाः, विलाययेयाथां, विलाययेध्वं, विलाययेय, विलाययेवहि, विलाययेमहि। ततः आशीलिङि परस्मैपदपक्षे विलाय्यात्, विलाय्यास्तां, विलाय्यासुः, विलाय्याः, विलाय्यास्तं, विलाय्यास्ता, विलाय्यासं, विलाय्यास्व, विलाय्यास्म। आत्मनेपदपक्षे विलाययीषीष्ट, विलाययीषीयास्तां, विलाययीषीरन्, विलाययीषीष्ठाः, विलाययीषीयास्थां, विलाययीषीध्वं, विलाययीषीय, विलाययीषीवहि, विलाययीषीमहि। ततः लुङि परस्मैपदपक्षे व्यलीययत्, एवं
व्यलीययत् व्यलीययतां व्यलीययन् व्यलीययः व्यलीययतं व्यलीययत व्यलीययं व्यलीययाव व्यलीययाम आत्मनेपदपक्षे व्यलीययत व्यलीययेतां व्यलीययन्त व्यलीययथाः व्यलीययेथां व्यलीययध्वं व्यलीयये व्यलीययावहि व्यलीययामहि लृङि परस्मैपदपक्षे व्यलाययिष्यत् व्यलाययिष्यत्तां व्यलाययिष्यन् व्यलाययिष्यः व्यलाययिष्यतं व्यलाययिष्यत व्यलाययिष्यं व्यलाययिष्याव व्यलाययिष्याम आत्मनेपदपक्षे व्यलाययिष्यत व्यलाययिष्येतां व्यलाययिष्यन्त व्यलाययिष्यथाः व्यलाययिष्येथां व्यलाययिष्यध्वं व्यलाययिष्ये व्यलाययिष्यावहि व्यलाययिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। अग्रे कथयति व्याख्याता लाधातोः लुगागमपक्षे आहा यतोहि लीधातोः एव तत्र नुक् भवति एवं खलु लाधातोः तु लुक् भवति एवं खलु ततः कथयति लाधातोः लुगागमे आह विलालयति इति मूले पश्यन्तु विलालयति विलालयति विलापयति वा घृतं विलापयति इत्यपि अग्रे रूपं वक्ष्यति परन्तु विलालयति इति कथयति अत्र लाधातोः लातेः आदादिकस्य कृतात्व लीयतेश्च ग्रहणं व्याख्यानात् इति अस्तु नाम लीधातुः अत्र कृतात्वभूतोऽपि वर्तते अपि च आदादिकः लादाने इति धातुः अपि अत्र गृह्यते इति भावः अस्तु अतः लुकि सति तत्र वि उपसर्गे च सति विलालि इति धातुः जायते अस्य लटि परस्मैपदपक्षे विलालयति विलालयतः विलालयन्ति विलालयसि विलालयथः विलालयथः विलालयामि विलालयावः विलालयामः आत्मनेपदपक्षे विलालयते विलालयेते विलालयन्ते विलालयसे विलालयेथे विलालयध्वे विलालये विलालयावहे विलालयामहे ततः लिटि परस्मैपदपक्षे विलालयाञ्चकार विलालयाञ्चक्रतुः विलालयाञ्चक्रुः विलालयाञ्चकर्थ विलालयाञ्चक्रतुः विलालयाञ्चक्र विलालयाञ्चकार विलालयाञ्चकर विलालयाञ्चकृप विलालयाञ्चकृम ततः भुविलिटि विलालयां बभूव विलालयां बभूवतुः विलालयां बभूवुः विलालयां बभूविध विलालयां बभूवथुः विलालयां बभूव विलालयां बभूव विलालयां बभूविव विलालयां बभूविम असिलिटि विलालयामास विलालयामासतुः विलालयामासुः विलालयामासिथ विलालयामासथुः विलालयामास विलालयामास विलालयामासिव विलालयामासिम ततः आत्मनेपदपक्षे विलालयाञ्चक्रे विलालयाञ्चक्राते विलालयाञ्चक्रिरे विलालयाञ्चकृषे विलालयाञ्चक्राथे विलालयाञ्चकृड्भे विलालयाञ्चक्रे विलालयाञ्चकृवहे विलालयाञ्चकृमहे ततः लुटि परस्मैपदपक्षे विलालयिता विलालयितारो विलालयितारः विलालयितासि विलालयितास्थः विलालयितास्था विलालयितास्मि विलालयितास्वः विलालयितास्मः आत्मनेपदपक्षे विलालयिता विलालयितारो विलालयितारः विलालयितासे विलालयितासाथे विलालयिताध्वे विलालयिताहे विलालयितास्वहे विलालयितास्महे लृटि परस्मैपदपक्षे विलालयिष्यति विलालयिष्यतः विलालयिष्यन्ति विलालयिष्यसि विलालयिष्यथः विलालयिष्यथ विलालयिष्यामि विलालयिष्यावः विलालयिष्यामः आत्मनेपदपक्षे विलालयिष्यते विलालयिष्येते विलालयिष्यन्ते विलालयिष्यसे विलालयिष्येथे विलालयिष्यध्वे विलालयिष्ये विलालयिष्यावहे विलालयिष्यामहे तथा लोटि परस्मैपदपक्षे विलालयतु विलालयतात् विलालयतां विलालयन्तु विलालय विलालयतात् विलालयतं विलालयत विलालयानि विलालयाव विलालयाम आत्मनेपदपक्षे विलालयतां विलालयेतां विलालयन्तां विलालयस्व विलालयेथां विलालयध्वं विलालयै विलालयावहै विलालयामहि लङि परस्मैपदपक्षे व्यलालयत् व्यलालयतां व्यलालयन् व्यलालयः व्यलालयतं व्यलालयत व्यलालयं व्यलालयाव व्यलालयाम आत्मनेपदपक्षे
व्यलालयता व्यलालयेतां व्यलालयन्ता व्यलालयथाः व्यलालयेथां व्यलालयध्वं व्यलालये व्यलालयावहि व्यलालयामहि। विधिलिङ्गपरस्मैपदपक्षे विलालयेत् विलालयेतां विलालयेयुः विलालयेः विलालयेतं विलालयेत विलालयेयं विलालयेव विलालयेम आत्मनेपदपक्षे विलालयेता विलालयेतां विलालयेरन् नैव विलालयेत विलालयेयातां विलालयेरन् विलालयेथाः विलालयेयाथां विलालयेध्वं विलालयेय विलालयेवहि विलालयेमहि। ततः श्रीलिङ्गिपरस्मैपदपक्षे विलाल्यात् विलाल्यास्तां विलाल्यासुः विलाल्याः विलाल्यास्तं विलाल्यास्ता विलाल्यासं विलाल्यास्व विलाल्यास्म आत्मनेपदपक्षे विलालयीषीष्ट विलालयीषीयास्तां विलालयीषीरन् विलालयीषीष्ठाः विलालयीषीयास्तां विलालयीषीढ्वं विलालयीषीय विलालयीषीवहि विलालयीषीमहि। ततः लुङिपरस्मैपदपक्षे व्यलीललत् व्यलीललत् व्यलीललतां व्यलीललन् व्यलीललः व्यलीललतं व्यलीललथ व्यलीललं व्यलीललाव व्यलीललाम आत्मनेपदपक्षे व्यलीललता व्यलीललेतां व्यलीललन्त व्यलीललथाः व्यलीललेथां व्यलीललध्वं व्यलीलले व्यलीललावहि व्यलीललामहि। आशीलिङ्गिपरस्मैपदपक्षे व्यलालयिष्यत् व्यलालयिष्यतां व्यलालयिष्यन् व्यलालयिष्यः व्यलालयिष्यतं व्यलालयिष्यता व्यलालयिष्यं व्यलालयिष्याव व्यलालयिष्याम आत्मनेपदपक्षे व्यलालयिष्यता व्यलालयिष्येतां व्यलालयिष्यन्त व्यलालयिष्यथाः व्यलालयिष्येथां व्यलालयिष्यध्वं व्यलालयिष्ये व्यलालयिष्यावहि व्यलालयिष्यामहि इति अत्र इमानि रूपाणि भवन्ति। ततः अग्रे अधुना किं कथयति व्याख्याता विलापयति मूले अस्ति खलु विलापयति वा घृतं नाम सर्वमपि अत्र स्नेहनिपातनविषयः वर्तते खलु सर्वोपि स्नेहनिपातनं तैलस्येव भवेत् इति नास्ति घृतस्यापि भवितुम् अर्हति एवं खलु व्याख्याता तु तैलम् इत्युक्तं खलु तत्र स्नेहस्य तैलस्य तत्र स्नेहः यस्मिन् द्रवे भवति तस्य कृते स्नेह इति शब्दः अपि प्रयोक्तुं शक्यते स च स्नेहः घृते अपि भवति तैले तु भवत्येव एवं खलु। आं ततः कथयति विलापयति कथयति लुगागमाभावे रूपम् इति कथयति एवं खलु। अतः तत्र लटिपरस्मैपदपक्षे नाम प्रकृते पुगेव भवति नाम लुक् यस्मिन् पक्षे न भवति तस्मिन् पक्षे इति भावः। अतः लटिपरस्मैपदपक्षे विलापयति विलापयतः विलापयन्ति विलापयसि विलापयथः विलापयथ विलापयामि विलापयावः विलापयामः आत्मनेपदपक्षे विलापयते विलापयेते विलापयन्ते विलापयसे विलापयेथे विलापयध्वे विलापये विलापयावहे विलापयामहे। लिटिपरस्मैपदपक्षे विलापयाञ्चकार विलापयाञ्चक्रतुः विलापयाञ्चक्रुः विलापयाञ्चकर्थ विलापयाञ्चक्रतुः विलापयाञ्चक्र विलापयाञ्चकार विलापयाञ्चकृव विलापयाञ्चकृम। भुविलिटि विलापयां बभूव विलापयां बभूवतुः विलापयां बभूवुः विलापयां बभूविथ विलापयां बभूवथुः विलापयां बभूव विलापयां बभूव विलापयां बभूविव विलापयां बभूविम। असिलिटि विलापयामास विलापयामासतुः विलापयामासुः विलापयामासिथ विलापयामासथुः विलापयामास विलापयामास विलापयामासिव विलापयामासिव। आत्मनेपदपक्षे विलापयाञ्चक्रे विलापयाञ्चक्राते विलापयाञ्चक्रिरे विलापयाञ्चकृषे विलापयाञ्चक्राथे विलापयाञ्चकृड्भे विलापयाञ्चक्रे विलापयाञ्चकृवहे विलापयाञ्चकृमहे। ततः लुटिपरस्मैपदपक्षे विलापयिता विलापयितारौ विलापयितारः विलापयितासे विलापयितासि विलापयितास्थः विलापयितास्था विलापयितास्मि विलापयितास्वः विलापयितास्मः। आत्मनेपदपक्षे विलापयिता विलापयितारौ विलापयितारः विलापयितासे विलापयितासाथे विलापयिताध्वे विलापयिताहे विलापयितास्वहे विलापयितास्महे। लुटिपरस्मैपदपक्षे विलापयिष्यति विलापयिष्यतः विलापयिष्यन्ति विलापयिष्यसि विलापयिष्यथः विलापयिष्यथ विलापयिष्यामि विलापयिष्यावः विलापयिष्यामः। आत्मनेपदपक्षे
विलापयिष्यते विलापयिष्येते विलापयिष्यन्ते विलापयिष्यसे विलापयिष्येथे विलापयिष्यद्वे विलापयिष्ये विलापयिष्यावहे विलापयिष्यामहे। ततः लोटि परस्मैपदपक्षे विलापयतु विलापयतात् विलापयतां विलापयन्तु विलापय विलापयतात् विलापयतं विलापयत विलापयानि विलापयाव विलापयाम। आत्मनेपदपक्षे विलापयतां विलापयेतां विलापयन्तां विलापयस्व विलापयेथां विलापयध्वं विलापयै विलापयावहै विलापयामहि। ततः लङि परस्मैपदपक्षे व्यलापयत् व्यलापयतां व्यलापयन् व्यलापयः व्यलापयतं व्यलापयत व्यलापयं व्यलापयाव व्यलापयाम। आत्मनेपदपक्षे व्यलापयत व्यलापयेतां व्यलापयन्त व्यलापयथाः व्यलापयेथां व्यलापयध्वं व्यलापये व्यलापयावहि व्यलापयामहि। विधिलिङ्गि परस्मैपदपक्षे विलापयेत् विलापयेतां विलापयेयुः विलापयेः विलापयेतं विलापयेत विलापयेयं विलापयेव विलापयेम। आत्मनेपदपक्षे विलापयेत विलापयेयातां विलापयेरन् विलापयेथाः विलापयेयाथां विलापयेध्वं विलापयेय विलापयेवहि विलापयेमहि। ततः आशीर्लिङ्गि परस्मैपदपक्षे विलाप्यात् विलाप्यास्तां विलाप्यासुः विलाप्याः विलाप्यास्तं विलाप्यास्त विलाप्यासं विलाप्यास्व विलाप्यास्म। आत्मनेपदपक्षे विलापयिषीष्ट विलापयिषीयास्तां विलापयिषीरन् विलापयिषीष्ठाः विलापयिषीयास्थां विलापयिषीढ्वं विलापयिषीय विलापयिषीवहि विलापयिषीमहि। ततः लुङि परस्मैपदपक्षे व्यलीलपत् व्यलीलपे व्यलीलपत् व्यलीलपतां व्यलीलपन् व्यलीलपः व्यलीलपतं व्यलीलपता व्यलीलपं व्यलीलपाव व्यलीलपाम। आत्मनेपदपक्षे व्यलीलपता व्यलीलपेतां व्यलीलपन्ता व्यलीलपथाः व्यलीलपेथां व्यलीलपध्वं व्यलीलपे व्यलीलपावहि व्यलीलपामहि। लृङि परस्मैपदपक्षे व्यलापयिष्यत् व्यलापयिष्यतां व्यलापयिष्यन् व्यलापयिष्यः व्यलापयिष्यतं व्यलापयिष्यत व्यलापयिष्यं व्यलापयिष्याव व्यलापयिष्याम। आत्मनेपदपक्षे व्यलापयिष्यत व्यलापयिष्येतां व्यलापयिष्यन्त व्यलापयिष्यथाः व्यलापयिष्येथां व्यलापयिष्यध्वं व्यलापयिष्ये व्यलापयिष्यावहि व्यलापयिष्यामहि इति इमानि अत्र रूपाणि भवन्ति। अग्रे कश्चन विचारः अत्र उपस्थाप्यते। कथयति ननु कृतात्वस्य ली धातोरपि एकदेशविकृतन्यायेन लीत्वा नुक् स्यात्। एवं खलु ली धातोः आत्वपक्षे अपि ली धातोः अपि एकदेशविकृतन्यायेन एकदेशविकृतमनन्यवत् एषा जिज्ञासा पूर्वमपि भवतां जाता स्यादेव। एवं खलु नाम आत्वाभावपक्षे रूपं तु उच्यते, परन्तु किम् आत्वपक्षे अपि नुक् स्याद्वा इति एतादृशशङ्कायां जातायां कथयति। इत्यतः ली ई इति पश्यन्तु, ली ई इति ईकारप्रश्लेषाद् आत्वपक्षे नुग्न, अतः आत्वपक्षे तु विलालयति इत्येव भविष्यति इति भावः। एवं खलु तत्र प्रश्लेषसामर्थ्यात् एतादृशः सिद्धान्तः अत्र उच्यते। अतः तत्र विलालयति इत्येव भविष्यति आत्वपक्षे। अतः आत्वाभावपक्षे एव नुक् ली धातोः इति भावः। एवं खलु ततः ला इति धातोः लुकः अभावे विलाययति, तत्तु पूर्वदेव रूपं भविष्यति। तानि रूपाणि उक्तानि, अतः तत्रापि अवधानं कर्तव्यं। समीचीनम्। अग्रे कथयति स्नेहद्रवे किं विलापयति, लोहं विलापयति। अत्र स्नेहद्रवः नास्ति, अत्र लौहे यः कोऽपि स्नेहः न भवति, सः तु कठोरः भवति। कथयति व्याख्याता नुग्लुकोरभावात् आत्वपक्षे पुकु इति। एवं खलु विलापयति इत्यादि रूपाणि उक्तानि एव अस्माभिः। अर्थभेदः भवति अत्र, परन्तु तावदेव। आत्वाभावे तु वृद्ध्यायादेशौ इति भावः, तत्र विलाययति।
इति भावः। नाम ली धातोः एव विषये इदम् उच्यमानम् अस्ति इति भावः। समीचीनम्। अयं कश्चन विशेषः अत्र भवति। इदानीम् अग्रे किञ्चन वार्तिकम् उच्यमानं वर्तते। तत्र ली धातोः क्वचित् नित्यतया आत्वम् अपेक्षितं केषुचित् अर्थेषु। तद् अग्रिमेण वार्तिकेन उच्यमानं वर्तते। अतः वार्तिकं वयम् आदौ पश्यामः। व्याख्याता तत्र इङ्गितं करोति प्रलम्भनाभिभवेति। मूले पश्यन्तु, प्रलम्भनाभिभवपूजासु लियो नित्यमात्वमशितिवाच्यम्। प्रलम्भनाभिभवपूजासु त्रयः विषयाः सन्ति अत्र। प्रलम्भनम्, अभिभवः, पूजा। लियः नाम लीति धातोः नित्यम् आत्वम् अशिति, अशितपरकत्वे सत्येव। शितिपरतः तु तथा नास्ति इति वार्तिकस्य अर्थः। तत्र व्याख्याता कथयति प्रलम्भनं नाम वञ्चना। सम्यक्। अभिभवः तिरस्कारः, पूजा प्रसिद्धा, नाम पूजा तु प्रसिद्धा अस्ति, सम्माननं, कस्यचित् अर्चना, पूजा कथयति। वार्तिकस्य अर्थमपि कथयन्नस्ति व्याख्याता। एषु अर्थेषु लीलिङ्गोः एज् विषये नित्यमात्मं वक्तव्यमित्यर्थः। एवं खलु। अतः नित्यात्वे सति णिचि पुकि च सति तत्र लापयते इति, नाम लापि इति भवति, तद् अग्रे रूपं वक्ष्यते। परन्तु प्रकृते णिचश्च इत्यनेन सूत्रेण तत्र उभयपदित्वं, नाम आत्मनेपदमपि परस्मैपदमपि अत्र प्राप्तं भवति। अतः प्रकृते इदानीम् आत्मनेपदविधायकं सूत्रम् अग्रे उच्यमानं वर्तते। तत् पठिष्यामः। तत् पठनानन्तरं वयम् अत्रत्यानि रूपाणि वदिष्यामः। उदाहरणानि च ग्रन्थे यानि उक्तानि सन्ति तानि द्रक्ष्यामः। सूत्रं वर्तते लियः सम्माननशालीनीकरणयोश्च इत्यस्ति। सूत्रे लियः इति प्रथमं पदं पञ्चम्यन्तं भवति। सम्माननशालीनीकरणयोश्च इति तत्र इत्यत्र सम्माननशालीनीकरणयोः इति सप्तम्यन्तं पदं भवति। च इति अव्ययपदं भवति। सम्माननञ्च शालीनीकरणञ्च, सम्माननशालीनीकरणे, तयोः सम्माननशालीनीकरणे इति इतरेतरयोगद्वन्द्वः अत्र भवति। व्याख्याता कथयति लियः इति लीलिङ्गोर्ग्रहणं, नाम ली इत्यपि गृह्यते, लीङ् इत्यप्यत्र गृह्यते। कथयति अनुदात्तङ्गितात्मनेपदमित्यतः आत्मनेपदमिति। णेरणौ यत्कर्मणौ चेत् सकर्तानाध्याने इत्यतः णेरिति चानुवर्तते। णेरणौ इत्यादि सूत्रम् अग्रे पठिष्यते। अनुदात्तङ्गितात्मनेपदमिति तु पूर्वं पठितमेव अस्ति। णिचश्च इति सिद्धे अकर्त्रभिप्रायार्थमिदम्, अकर्त्रभिप्राये क्रियाफले गम्यमाने अपि आत्मनेपदत्वमेव भवतु, तदर्थम् इदं सूत्रमत्र आरभ्यते इति भावः। समीचीनम्। अस्तु, अस्य सूत्रस्य अर्थम् अत्र कश्च विशेषः उच्यमानः अस्ति, उदाहरणानि, तत्सर्वं वयम् अग्रिमे पाठे द्रक्ष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः।
श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिरहरदिवन्तोऽष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च णिच् प्रकरणस्यास्य अस्माकं क्रमे एषः एकादशः पाठः सम्पन्नः भवति। अग्रिमे पाठे पुनः उपस्थिताः भविष्यामः। नमः सर्वेभ्यः श्रोतृभ्यः भवतु।